ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 27तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 27तमे पाठे तत्र जानपदगुण्डकोणस्थल इत्यादि सूत्रस्य तत्र अवशिष्टानि अन्यानि उदाहरणानि अपि साधितानि। तत्र नीलशब्दादपि ङीष् भवति, नीली इति शब्दः भवति, परन्तु अर्थविषये तत्र महदेव चिन्तनं कृतं। नीली अनाच्छादनं चेत् नीला अन्या, नील्या रक्ता शाठी इति अर्थः तत्र दृष्टः। तत्र यद्यपि तद्धिते पठिष्यते वार्तिकं, परन्तु अत्रापि आवश्यकतानुसारं पठितं। नील्या अन् वक्तव्यः इति, तेन अन् प्रत्ययः भवति। अनाच्छादने अपि न सर्वत्र, परन्तु तत्र ओषधौ प्राणिनि च एव भवति। अतः नीली नीलिगौः इति रूपं। नीली नाम औषधिविशेषः, अपि च नीलिगौः इति। संज्ञायां गम्यमानायां तु विकल्पेन भवति इति संज्ञायां वा इति वार्तिकेन पठितम्। अतः नीली नीला इति रूपद्वयम् उभयथा अपि भवति इति। ततः कुशी अयो विकारश्चेत् कुशा अन्या इति उदाहरणं दृष्टं। कामुकी मैथुनेच्छा चेत् कामुका अन्या। कबरी केशानां सन्निवेशः चेत् कबरा अन्या इत्यादीनि इमानि अपि उदाहरणानि दृष्टानि। ततः शोणात् प्राचाम् इति सूत्रं पठितं। शोणशब्दादपि स्त्रीत्वविवक्षायां तत्र ङीष् प्रत्ययः भवति प्राचां मते। अतः शोणी शोणा इति उदाहरणद्वयं साधितम्। ततः वोतो गुणवचनात् इति सूत्रं पठितम्। उदन्तात् गुणवाचिनः वा ङीप् स्यात्, विकल्पेन ङीप् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। तत्र बालमनोरमाकारमतानुसारेण ङीप् भवति। ङीष् तु न भवति तस्य मते, अन्येषां मते तु ङीष् भवति इति तत्र उक्तम्। तत्र गुणशब्दविषये चर्चा प्रचलति। यद्यपि पूर्वम् उदाहरणं दृष्टमस्माभिः, यथा गुणवाचकः शब्दः मृदु इति अस्ति, सः उकारान्तः वर्तते, गुणवचनः च वर्तते। यथा मृदुः, कोमलं, कठोरः, रक्तं, पीतम् इत्यादयः गुणवाचकाः शब्दाः भवन्ति खलु। ते अत्र गृह्यन्ते, न तु अदेङ् गुणः इति। यद्यपि मूले तत्र महती चर्चा नास्ति, परन्तु मूले अस्माभिः तत्र मृद्वी मृदुः इति रूपद्वयं साधितं। परन्तु नाम तदेव व्याख्यायां कः नाम गुणः इत्येतस्मिन् विषये महती एव चर्चा काचित् दृश्यते। अतः तद् अस्माभिः ह्यः किञ्चित् पठितं, किञ्चित् अद्य पठनीयं। तदनन्तरं प्रत्युदाहरणे प्रवेक्ष्यामः। तत्र भाष्ये सत्त्वे निविशते अपैति पृथक् जातिषु दृश्यते। आधेयश्च अक्रियाजश्च सः असत्त्वप्रकृतिः गुणः इति उक्तं वर्तते। अस्य गुणशब्दस्य व्याख्यानं तत्र व्याख्यात्रा कृतं। नाम सत्त्वे तत्र चतुर्धः उच्यते। सत्त्वे निविशते अपैति यः सः गुणः भवति। पृथक् जातिषु अपि दृश्यते यः सः गुणः भवति। आधेयः अक्रियाजश्च यः भवति सः गुणः भवति। किञ्च असत्त्वभूतः अपि गुणः भवति इति
एवं रीत्या तत्र अस्माभिः व्याख्यायां पठितं। समीचीनं। तदनन्तरं तत्र तस्मिन्नेव सन्दर्भे अस्माभिः व्याख्यायां गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थं पठिताः। तत्र उक्तम् असत्त्वप्रकृतिरिति अद्रव्यस्वभाव इत्यर्थः, द्रव्यभिन्नः इति यावत्। अत्र मात्रपदेन सत्ताजातेः अपैति इत्यनेन द्रव्यत्वस्य पृथग्जातिषु दृश्यते इत्यनेन गोत्वादिजातेश्च निरासात् तद्भिन्नत्वम् इति लब्धम्। आधेयश्च अक्रियाजश्च इत्यनेन क्रियानिरासात् क्रियाभिन्नत्वं लब्धम्। असत्त्वप्रकृतिः इत्यनेन द्रव्यस्य निरासात् द्रव्यभिन्नत्वं लब्धम्। तथा च जातिभिन्नत्वे सति क्रियाभिन्नत्वे सति द्रव्यभिन्नत्वे सति समवेतत्वं गुणलक्षणं निकृष्टं वेदितव्यम्। समवेतत्वाभावात् अभावनिरासः इति। तत्र न्यायशैल्या भाष्यस्य व्याख्यानं कुर्वता तत्र व्याख्यातः तत्र गुणशब्दस्य विवेचनं कृतं, क्रियमाणं च वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च सप्तविंशतितमः पाठः अस्माकं क्रमे सम्पन्नः गतपाठः। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे अष्टाविंशतितमः पाठः अग्रे आरब्धो भवति। स चायम् अष्टाविंशतितमः पाठः अस्माभिः व्याख्यातुः एतां पङ्क्तिमादाय आरभ्यते। पङ्क्तिः इत्थं भवति। अत्र नित्यद्रव्यवृत्तयः विशेषणास्त्वनन्ताः एव इति तार्किकाभिमतविशेषपदार्थाङ्गीकारे तद्भिन्नत्वं निवेश्यम् इति। नित्यद्रव्यवृत्तयः विशेषास्तु अनन्ताः भवन्ति इति। इति तार्किक अभिमतविशेषपदार्थाङ्गी नाम तत्र नैयायिकैः अभिमतः यः विशेषपदार्थः तस्य अङ्गीकारे तद्भिन्नत्वम् अपि निवेश्यं, नाम तस्मात् भिन्नः एव गुणः कश्चन भवति इति उच्यते। एवं खलु। ततः भाष्ये अन्यत्रापि गुणविषये चर्चा कृता वर्तते। कथयति आकडारादेका संज्ञा इति सूत्रभाष्ये तु समासकृदन्ततद्धितान्त अव्ययसर्वनामजातिसङ्ख्यासंज्ञाशब्द व्यतिरिक्तम् अर्थवच्छब्दस्वरूपं गुणवचनं भवति इत्युक्तम्। एतत् किञ्चित् सरलतया अवगम्यते वा न वा? नाम समासकृदन्ततद्धितान्त अव्ययसर्वनाम जातिसङ्ख्यासंज्ञाशब्दव्यतिरिक्तं नाम एतेन स्युः, एतेभ्यः भिन्नमेव स्यात् शब्दस्वरूपं गुणवचनसंज्ञं भवति। तादृशं शब्दस्वरूपं गुणवचनसंज्ञकं भवति इति तत्र उक्तं वर्तते। कथयति तदिदं प्रकृतसूत्रभाष्यस्थलक्षणस्य उक्तस्य प्रपञ्चनपरं वेदितव्यम्। पश्यन्तु, नाम ओतो गुणवचनात् इत्यत्र गुण इत्यस्य लक्षणमुक्तं खलु। किं? सत्त्वे निविशते अपैति पृथग्जातिषु दृश्यते आधेयश्च क्रियाजश्च सो सत्त्वप्रकृतिर्गुणः। अतः अस्यैव प्रपञ्चनम् अस्ति। आकडारादेका संज्ञा इत्यत्र प्रकारान्तरेण यद् गुणलक्षणम् उक्तं तद् भिन्नं नास्ति, अस्यैव प्रपञ्चनं वर्तते इति खलु। परन्तु आकडारसूत्रभाष्ये सङ्ख्याशब्दभिन्नत्वम् अपि उपात्तम्।
एवं खलु तदप्यु तदप्यु तदपि उक्तलक्षणे निवेश्यं। नाम उक्तलक्षणं किं श्लोकेन यद् लक्षणम् उक्तं वर्तते तत्र सङ्ख्याभिन्नत्वविषये चर्चा न कृता वर्तते। अतः तत्र इदमपि निवेश्यं यद् भाष्यकारेण आकडारा इत्यत्र पश्चादुक्तं वर्तते इति भावः। एवं खलु कथयति न चैवमपि मृदुपट्वादिशब्दानां गुणादिविशिष्टद्रव्यवाचित्वात् गुणवचनत्वाभावः इति वाच्यम्। एवं खलु नाम मृदुपटु इत्यादि शब्दाः वर्तन्ते खलु, इत्यादयः शब्दाः वर्तन्ते खलु, तेषां गुणविशिष्टद्रव्यवाचकत्वं वर्तते इति कृत्वा गुणवचनत्वाभावः इति वाचनं गुणवचनत्वमेव तेषां न भवति इति न वक्तव्यम्। अद्रव्यम् इत्युक्तं खलु, गुणः द्रव्यं न भवति, परन्तु एते शब्दाः गुणविशिष्टद्रव्यवाचकाः तु भवन्ति खलु। तत्सत्यं गुणविशिष्टद्रव्यवाचकाः भवन्ति, गुणवाचकाः साक्षात् द्रव्यवाचकाः तु न भवन्ति खलु। परन्तु तदेव गुणविशिष्टद्रव्यवाचकत्वात् मृद्वादिशब्दानामपि तत्र गुणवचनत्वाभावः भवेत् इति न वक्तव्यं। कुतः कथयति गुणवचन इति अनवर्थसंज्ञया गुण वाचित्वस्य एव विवक्षितत्वात्। गुणोपसर्जनवाचित्वस्य एव नाम तत्र गुणवचनं यद्वर्तते साक्षात् यथा मृदुः कोमलम् इत्यादिकं वर्तते खलु, तत्र गुणम् उक्तवान् इति गुणवचनः एवं कथ्यते, अथवा गुणः उच्यते अनेन इति गुणवचनः। अतः किं कथयति नाम तत्र गुणवचनमिति अन्वर्थसंज्ञा वर्तते। यथा सर्वनामसंज्ञा अन्वर्थसंज्ञा वर्तते इति अस्माभिः पूर्वं पठितं खलु, एवमेव गुणवचन इति अन्वर्थसंज्ञा वर्तते। सम्यक् गुणवचन इति अन्वर्थसंज्ञया गुणोपसर्जनद्रव्यवाचित्वस्य एव विवक्षितत्वात्। गुणोपसर्जनद्रव्यवाचकत्वमेव यस्य गुणवाचकस्य शब्दस्य वर्तते तस्य एव गुणवाचकत्वं, न तु गुणविशिष्टस्य द्रव्यस्य कृते गुणशब्दः व्यवहर्तव्यः इति अत्र अभिप्रायः। कथयति एवञ्च रूपशब्दस्य न गुणवचनता, रूपशब्दः यः वर्तते तस्य गुणवचनता नास्ति। कुतः तस्य प्राधान्येन रूपवाचितया रूपवति प्रयोगाभावात्। नाम रूपवाचकः वर्तते, पुनः तस्य प्राधान्येन रूपवति प्रयोगः न क्रियते इति कृत्वा तस्य गुणवाचकत्वं नास्ति इति। तत्र प्राधान्येन तस्य तद्गुणवती अपि प्रयोगः जायमानः स्यात्, तादृशः शब्दः एव गुणवाचकः इति अग्रे कथयति। रूपादिशब्दस्यापि गुणवचनशब्देन ग्रहणे गुणवचनेभ्यो मतुपो लुगिष्टः इत्यत्रापि रूपादिशब्दानां ग्रहणापत्तौ रूपो घटः इत्यादि प्रयोगापत्तेः इति। एवं खलु न, यदि रूपादिशब्दानामपि गुणवचनत्वं यदि स्वीक्रियेत तर्हि गुणवचनेभ्यः मतुपः लुकिष्टः मतुप्रत्ययः अग्रे वक्ष्यते, तदस्य अस्त्यस्मिन् इति इत्येतस्मिन् अर्थे मतुप् इति विधीयते। एवं खलु कथयति इत्यत्रापि रूपादिशब्दानां ग्रहणापत्तौ, रूपशब्दः गुणवचनत्वेन
स्वीकृतः भविष्यति। रूपो घटः इति अनिष्टं रूपं लब्धं भविष्यति इति भावः। रूपः अस्य अस्ति इति रूपवान्, तत्र मतुप् प्रत्ययः वर्तते। एवं खलु। सः च मतुप् तत्र लोपं प्राप्नोति। तर्हि तत्र गुणवचनशब्देन रूपशब्दस्यापि ग्रहणं यदि जातं तर्हि अस्मादपि मतुपः लोपे सति रूपवान् घटः इति अपेक्षितं रूपं न भविष्यति, रूपः घटः इति अनिष्टं रूपं भविष्यति इति भावः। कथयति प्रपञ्चितं चैतत् अरुणाधिकरणे अस्माभिः अध्वरमीमांसा कुतूहलवृत्तौ इति स्वस्य व्याख्यानग्रन्थस्य एड्वर्टैस्मेण्ट् कुर्वन् अस्ति व्याख्याता। न सम्यगेव अस्ति, सम्बन्धः अस्ति, अतः नितरां वक्तुं शक्यते, क्लेशः नास्ति। अतः तत्रापि अस्माभिः इदं प्रपञ्चितं वर्तते, तत्रापि इदं प्रतिपादितं वर्तते इति भावः। अस्तु, एतावता केचन विचाराः उद्ग्रन्थस्थाः अस्माभिः श्रुताः। अत्र यावत् चिन्तनं क्रियते तावत् स्पष्टीकरणम् अधिकं भवितुमर्हति। कदाचित् सकृत्श्रवणेन एते विषयाः बुद्धौ प्रविष्टाः न स्युः, अथवा तदेव पदार्थज्ञानम् ईषत् तदेव तर्कशास्त्रं किञ्चित् अस्माकं बुद्धौ उपस्थितं भवति यदि, तर्हि प्रकृते कृतस्य विवरणस्य अस्माभिः तत्र स्पष्टता कर्तुं शक्यते। समीचीनं। ततः सामान्येन च गुणशब्दः ज्ञायते खलु, नाम तदेव यथा मृदुः, कटुः, कोमलः, कठोरः इत्यादयः शब्दाः गुणवाचकाः वर्तन्ते। तत्रैव यदि उकारान्तः वर्तते तर्हि विकल्पेन तत्र ङीप् प्रत्ययः भवति अथवा ङीष् भवति। नाम बालमनोरमाकारमतेन ङीप्। समीचीनम् इति भावः। अग्रे व्याख्याता कथयति शुचिरिति। तत्र मूले उक्तम् उतः किं शुचिः इति। नाम गुणवाचकः शब्दः उकारान्तः एव अपेक्षितः, तद्भिन्नः नापेक्षितः। व्याख्याता कथयति शुक्ला इत्यर्थः। रक्तपीतशुक्ल इत्यादयः शब्दाः अपि गुणवाचकाः एव वर्तन्ते। अतः शुचि इति गुणवाचकः अस्ति, परन्तु तस्मात् तत्र ङीप् न भवति। कुतः? उकारान्तत्वं नास्ति, इकारान्तत्वं भजते शुचिरिति इति शब्दः इति भावः। अतः शुचिः इति तथैव तिष्ठति इति भावः। एवं खलु। उतः किं शुचिः इति पृष्टम्। अग्रे पृच्छति गुणः किम्? आखुः। गुणवाचकः सः शब्दः अपेक्षितः, व्यक्तिवाचकः नापेक्षितः। तर्हि तत्र प्रत्युदाहर्यते आखुः। कः अर्थः? आखुः इत्यस्य मूषिका इत्यर्थः। एवं खलु। मूषिकार्थे अयं शब्दः प्रयुज्यते। कथयति आखोस्तु जातिविशिष्टद्रव्यवचनत्वात् उक्तगुणवचनत्व अभावान् न ङीप्। एवं खलु। जातिविशिष्टद्रव्यवचनत्वं वर्तते तस्य, गुणवचनत्वं नास्ति। यद् गुणवचनत्वम् अत्र अपेक्षितं तत्र नास्ति। एवं खलु। अपि च तत्र गुणवचनत्वस्य अङ्गीकाराय आकडारादि नाम गुणवचनत्वम् अवगन्तुं कारिका उक्ता एतत् सूत्रगता सा वा अथवा आकडारादेका संज्ञा इत्यत्र भाष्ये यद् गुणलक्षणमुक्तं तद्वा अस्माभिः उभयोः एकं वा अस्माभिः दृढतया बुद्धौ स्थाप्यते चेत् पर्याप्तं भवति। आखु इत्यत्र तादृशं किमपि न सङ्गच्छते।
अतः स्त्रियाम् अपि तत्र आखुः इत्येव भवति। एवं खलु? अन्यथा आक्फी इति अपि अनिष्टं रूपं पक्षे भवति स्म, तत्तु नापेक्षितम्। सम्यक् अग्रे कथयति, खरु संयोगोपधान्न इति वार्तिकं मूले उक्तं वचनं कथयति। खरु संयोगोपधान्न इत्यस्ति खलु मूले। इदं वार्तिकं वर्तते। तत्र व्याख्याता कथयति, खरुश्च संयोगोपधश्च इति समाहारद्वन्द्वः। खरुश्च संयोगोपधश्च, संयोगः उपधा यस्य सः संयोगोपधः। एवं खलु? अतः संयोगश्च खरुश्च संयोगोपधश्च, खरु संयोगोपधं, तस्मात् खरु संयोगोपधात् न इति अव्ययपदं भवति। अग्रे कथयति, खरुशब्दात् संयोगोपधाच्च वोतो गुणवचनात् इति ङीप् न इत्यर्थः। एवमस्ति खलु? एवं ततः कथयति, खरुशब्दात् संयोगोपधाच्च वोतो गुणवचनात् इति ङीप् न इत्यर्थः। कथयति, खरुशब्दम् अप्रसिद्धं व्याचष्टे, नाम खरुशब्दः अप्रसिद्धः वर्तते, तथा प्रसिद्धः नास्ति। अतः व्याख्याति किं, पतिं वरा कन्या, मूले कथयति खरुः पतिं वरा कन्या। कथयति, पतिलाभोत्कण्ठावतीत्यर्थः, नाम पतिलाभस्य, पतिप्राप्तेः उत्कण्ठा भवति यस्यां, पतिः प्राप्तव्यः इति, सा तादृशी कन्या खरु इत्युच्यते। अतः तत्र वोतो गुणवचनात् इत्यनेन सूत्रेण ङीप् प्राप्तः भवति, सः एतेन वार्तिकेन बाध्यते। अतः खरुः इत्येव भवति। व्याख्याता अग्रे कथयति, औत्कण्ठ्यलक्षणगुणोपसर्जनद्रव्यवाचितया गुणवाचित्वात् इति गुणवाचित्वात् प्राप्तिः। नाम गुणवचनत्वस्य यल्लक्षणं पूर्वमुक्तं तल्लक्षणम् अत्र सङ्गच्छते इति भावः। एवं खलु? अतः प्रकृते विकल्पेन ङीप् प्राप्नोति इति। ततः पाण्डुरिति, मूले उक्तं खलु पाण्डुः, श्वेता इत्यर्थः। कथयति, संयोगोपधत्वान्न ङीप्, उकारान्तः वर्तते, परन्तु संयोगोपधः वर्तते। उपधावर्णः यः वर्तते तत्र संयोगः वर्तते, णकारडकारयोः मध्ये संयोगः वर्तते। अतः संयोगोपधः अयं पाण्डु इति शब्दः वर्तते। अतः अस्मात् पाण्डु इति शब्दात् अपि परतः तत्र ङीप् न भवति। गुणवाचकः एषः शब्दः, ङीप् न भवति, परन्तु किमपि न भवति, तत् तथैव तिष्ठति, यतोहि अदन्तत्वं नास्ति, अतः टाप् अपि न प्राप्नोति। अतः पाण्डुः इति सिद्ध्यति। सम्यक्। अग्रे कथयति, मूले एतावानेव विशेषः वर्तते। अत्र वोतो गुणवचनात् इति सूत्रस्थः विशेषः सम्पन्नतां गतः भवति। इदानीं वयम् अग्रिमं सूत्रमत्र पठामः। अग्रिमं च भवति सूत्रम् एवं, बह्वादिभ्यश्च इत्यस्ति। बह्वादिभ्यः पञ्चमी विभक्तेः बहुवचनान्तं भवति, च इति अव्ययपदं भवति। तत्र बहु आदिः येषां ते बह्वादयः, तेभ्यः बह्वादिभ्यः वोतो गुणवचनात् इत्यस्मात् वा अपि च गुणवचनात् इति च अनुवर्तते। नैव गुणवचनात् इति न, वा इत्येव अनुवर्तते।
अन्यतो ङीष् इत्येतस्मात् ङीष् इत्यनुवर्तते। अनुसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इत्येते अधिकाराः अत्रापि यथा पूर्वं वर्तन्ते। तत्र किं कथयति व्याख्याता इति पश्यामः। कथयति बह्वी बहुरिति नैव, ततः अपि पूर्वं बह्वादिभ्यश्च कथयति गुणवचनत्वादेव सिद्धे बहुग्रहणं व्यर्थमेवेति प्राञ्चः इति। इति प्राञ्चः नाम प्राचीनाः विद्वांसाः कथयन्ति। गुणवचनत्वादेव सिद्धे बहुग्रहणं व्यर्थम् एवं नाम बह्वादिगणे न बहुशब्दः गुणवाचकः वर्तते इति अभिप्रायः अस्ति अत्र। कः बहुशब्दः गुणवाचकः वर्तते, अतः तस्य ग्रहणम् अस्मिन् गणे कर्तव्यम् इति अनपेक्षितम् आवश्यकं नास्ति। इति प्राचीनाः विद्वांसः कथयन्ति इति। तत्र गतसूत्रेण एव बहु इति शब्दात् ङीप् विकल्पः अथवा ङीष् विकल्पः सिद्ध्यति स्म। बह्वी बह्वः अथवा बह्वी बहुः इति रूपद्वयं लभ्यते स्म। परन्तु तत्र नाम तथापि बहु इति ग्रहणं कृतम् इति चेत् इदं व्यर्थमेव इति कथयन्ति प्राचीनाः। ततः उक्तं वस्तुतस्तु अनुपदोदाहृत आकडारसूत्रभाष्यरीत्या आकडारादेका संज्ञा इति सूत्रभाष्यं पुरस्कृत्य गतसूत्रस्य व्याख्यायां तत्र उदाहरणं प्रदत्तं खलु। संख्याशब्दानां गुणवचनत्वाभावात् तत्र संख्याशब्दाः ये वर्तन्ते तेषां गुणवचनत्वं न भवति। गुणवचनत्वाभावात् अप्राप्तस्य ङीषः विधानार्थं बहुग्रहणमिति आहुः। बहुशब्दः संख्यावाचकः अस्ति, बहुगणवतुरिति संख्या। तत्र तस्य ग्रहणं तस्मिन् सूत्रे न कृतं वर्तते। नाम तत्र आकडारादेका संज्ञा इति सूत्रे भाष्ये संख्याशब्दाः तु न परिगणिताः वा न वा। अतः गतसूत्रेण वस्तुतः अत्र ङीष् न प्राप्तः भवति, सः विहितः भवतु, एतदर्थम् इदं सूत्रमत्र आरभ्यते इति भावः। नैव अस्मिन् सूत्रे बहु इति शब्दः पठ्यते इति भावः। सम्यक्। अग्रे कथयति बह्वी बहुरिति एवमस्ति खलु। तत्र बह्वी बहुः कथयति वैपुल्यवाची बहुशब्दोऽयम्। कथयति त्रित्वादि समनियतसंख्याविशेषवाचित्वे तु एकवचनानुपपत्तेः इति। तथा चेत् एकवचनत्वम् अत्र नोत्पद्येत यदि त्रित्वादि समनियतसंख्याविशेषवाचित्वम् अस्य स्वीक्रियेत, अतः वैपुल्यार्थः अत्र स्वीकर्तव्यः इति। कथयति वैपुल्यवाचित्वे बहुगणवतुरतिसंख्या इति संख्याशब्दत्वात् न गुणवचनत्वमिति न वैयर्थ्यम् इति भावः। नाम गुणवचनत्वं न भवति। अतः बहुशब्दस्य प्रकृते पाठस्य वैयर्थ्यं नास्ति। अतः गतसूत्रेण विकल्पेन ङीप् न प्राप्तः भवति, परन्तु एतेन सूत्रेण ङीप् विधिः तत्र विधीयते। एतादृशगुणवचनात् शब्दादपि बहुवादिगणपठितानाम् अपि बहुवादिगणपठितेभ्योऽपि इति भावः। सम्यक्। तर्हि बह्वी बहुः इति रूपद्वयं खलु साधितं। अतः बहु इति शब्दादेव वस्तुतः ङीप् प्रत्ययः। ततः समासः नैव समासः तु न भवति, प्रातिपदिकसंज्ञा ततश्च
अत्र बह्वी इति अस्ति खलु, नैव नैव नैव, बहु इति शब्दात् ङीप् भवति, यण् भवति, बह्वी तावदेव, पक्षे बह्वीः इति भवति, एतावदेव खलु। समासकल्पना मया असङ्गता अविचिन्त्य उक्ता। अस्तु, भवतु। अग्रे प्रकृते वार्तिकम् अस्ति। तद्विषये किं कथयति चेत् कृदिकारादत्तिनः इत्यस्ति। मूले पठितं तद्। कृत् इति वार्तिकस्य प्रथमं पदं भवति, इकारात् इति द्वितीयं पदं भवति, अक्तिनः इति च तृतीयं पदं भवति। कृत् इति नैव, कृदिकारात् इति एकं पदमत्र मन्तव्यं। कृच्चासौ इकारश्च कृदिकारः, तस्मात् कृदिकारात्। वार्तिकं नास्ति, गणसूत्रमिदमस्ति। व्याख्याता कथयति तत्र इति बह्वाद्यन्तर्गणसूत्रं, बह्वादिगणे अन्तर्भवति इदं सूत्रं। गणसूत्रद्वयम् अत्र पठ्यते। बह्वादिगणे के के शब्दाः अन्तर्भवन्ति इति तेषां शब्दानां सकृत् अस्माभिः पाठः कर्तव्यः। प्रकृतगणे शब्दाः भवन्ति एवं, तत्र बहु, पद्धति, अंचति, अंकति, अंहति, शकटि, शकति, शक्तिशस्त्रे इति अपि गणसूत्रमेव। शारी, वारी, राति, राधि, शाधि, अहि, कपि, यष्टि, मुनि, इतः प्राण्यङ्गात् गणसूत्रं। कृदिकारादत्तिनः गणसूत्रं। सर्वतोक्तिनर्थादित्येके गणसूत्रम्। अग्रे पठिष्यते कौमुद्याम् इदं गणसूत्रद्वयम्। एकं तु पठ्यमानमेव अस्ति, कृदिकारादत्तिनः। अग्रे शब्दाः भवन्ति चण्ड, अराल, कृपण, कमल, विकट, विशाल, विशङ्कट, भरुज, ध्वज, चन्द्रभागान्नद्याम् इत्यपि गणसूत्रम्। तत्र चन्द्रभागानद्याम् एवं पाठभेदः अपि दृश्यते। कल्याण, उदार, पुराण, अहन्, क्रोड, नख, खुर, शिख, बाल, शाफ, गुद, एते शब्दाः वर्तन्ते। आकृतिगणः अयं भवति। अतः तस्मात् भग, गल, राग इत्यादयः शब्दाः अपि कैश्चित् अत्र अन्तर्भाव्यन्ते। अस्तु, तत्रैव गणसूत्रमिदं कृदिकारादत्तिनः। गणसूत्रस्य व्याख्यां कथयति ग्रन्थकारः। कृतः यः इकारः, कृतप्रत्ययाः भवन्ति खलु, कृदतिङ्, तस्य यः इकारः तदन्तात् प्रातिपदिकात् ङीष् वा स्यात्, विकल्पेन ङीष् भवति, न तु क्तिन्नन्तात् इत्यर्थः। तत्र मम पुस्तके तुक्ति इति एकम् असंहितम् आगतं वर्तते, नन्तात् इति भिन्नम् आगतं वर्तते। यदि भवतामपि इदमेव पुस्तकम् अस्ति तर्हि तत्र तु एतदनन्तरं संहिता याः अभावः कर्तव्यः, असंहिता कर्तव्यः, क्ति इति न एतेन सह योजनीयम्। यदि सम्यक् अस्ति तर्हि क्लेशः नास्ति। न तु क्तिन्नन्तात् इत्यर्थः। नाम इकारान्तः यः कृतप्रत्ययः तस्मात् स्त्रियां ङीष् प्रत्ययः विकल्पेन भवति, सम्यक्। परन्तु सः इकारान्तः क्तिन् प्रत्ययः न स्यात्। क्तिन् इति प्रत्ययस्यापि ति इत्येव अवशिष्यते। नाम ति इति अवशिष्यते, तस्य अपि अन्ते इकारः एव भवति, परन्तु ततः ङीष् न भवति। ततः साध्यते रात्रिः रात्री मूले रूपद्वयं साधितं खलु। तर्हि कथमत्र क्तिन् कृतप्रत्ययः कः भवति अत्र इति चेत् तद् कथयति व्याख्यातः। राशदिभ्यां त्रिपु इति
राधातोः औणादिकस्त्रिपु त्रिपु इति प्रत्ययः भवति, तस्य त्रि इति अवशिष्यते। औणादिकः अयं प्रत्ययः भवति। उणादिनाञ्च कृत्वं भवति, यतोहि कृत्सु उणादयः मताः वर्तन्ते सूत्रकारेण, उणादयो बहुलम् इत्युक्त्वा। शाकटायनाचार्यश्च उणादीनां सूत्राणां प्रणेता भवति, तदग्रे पठिष्यते। तर्हि रात्रि, तर्हि इकारान्तः वर्तते, अतः रात्रिः इत्यपि भवति, रात्री इत्यपि भवति। अग्रे कथयति गुणवचनत्वाभावात् उदन्तत्वाभावात् च अप्राप्ते वचनम्। भवतो गुणवचनात् इत्यनेन न प्राप्तम्, अतः इदं वचनम् आरब्धम्। तत्र पुनः अग्रे वार्तिकं सर्वतोक्तिन्नर्थादित्येके इत्यस्ति। सर्वतः अर्थात् सर्वस्मात् अपि शब्दात्, तिन्नर्थात् तत्र व्याख्यातः कथयति, गणसूत्रस्य अर्थं कथयति इत्यपि बह्वाद्यन्तरगणसूत्रमेव। कथयति कृदिकारान्तात् अकृदिकारान्तात् अपि ङीषु वा स्यात्, न तु तिन्नर्थकप्रत्ययान्तादित्यर्थः। नाम सर्वोऽपि कृद् इकारान्तः वा भवतु, तदभिन्नः वा भवतु, सर्वस्मात् सर्वविधादपि शब्दात् यः इकारान्तः वर्तते ङीष् विकल्प्यते, परन्तु सः नाम इकारान्तः यः भवति सः तिन्नर्थकप्रत्ययान्तः न भवेत्। तिन् प्रत्ययः यस्मिन् अर्थे विधीयते तस्मिन् अर्थे सः न स्यात्, एवं खलु। तत्र नाम तिन् इति यः प्रत्ययः भवति सः स्त्रियां भावे विधीयते खलु। अतः तादृशे अर्थे कश्चन इकारान्तः शब्दः अथवा तत्र तादृशे अर्थे तिन्नर्थे तत्र कश्चन प्रत्ययः न विहितः भवेत्, एवं खलु। परन्तु तदेव तिन्नर्थकप्रत्ययान्तभिन्नः सः शब्दः भवेत् इति। तिनः अर्थः तिन्नर्थः, न तिन्नर्थः अक्तिन्नर्थः, तस्मात् अक्तिन्नर्थात्, सर्वतः अक्तिन्नर्थात् इति एके, नाम इति अन्ये केचन आचार्याः इच्छन्ति इति भावः। इति गणसूत्रस्यास्य अर्थः उदाहरणेषु स्पष्टता भविष्यति। तत्र उदाह्रियते शकटिः शकटी इति। कथयति शकटिशब्दस्य अव्युत्पन्नप्रातिपदिकत्वात् कृदन्तत्वाभावात्, नाम इदम् अव्युत्पन्नं प्रातिपदिकं वर्तते, किञ्च कृदन्तत्वमपि अस्य नास्ति। सर्वतः इति वचनम्, अतः सर्वतः इत्युक्तं, नाम सः शब्दः कृदन्तत्वं भजेत अथवा न भजेत। कथयति अव्युत्पत्तिपक्षे शब्दः अपि उदाहरणं बोध्यम्। अव्युत्पत्तिपक्षे यतोहि उणादीनाम् अव्युत्पत्तिपक्षोऽपि अस्ति खलु, उणादयः अव्युत्पन्नानि प्रातिपदिकानि, तदा रात्रिशब्दः अपि उदाहरणं तत्र भवति। दलप्रयोजनम् अधुना कथयति अक्तिन्नर्थात् किम् अजननिः इति। कथयति स्त्रियां तिन् इत्यधिकारे आक्रोशे नञ्यनिः इति नञ् उपपदे जनेः अनिप्रत्ययः
एवं खलु। नै उपपदे सति जन् इति धातोः अनि प्रत्ययः विधीयते। न जन् अनि नलोपोनयः इति भवति अजन् अनि अजननि इति रूपं सिद्धं भवति। सम्यक् कथयति। अक्तिनः इत्युक्तौ अत्र निषेधो न स्यात्। अक्तिनः इति यदि उक्तं गतवार्तिके गतगणसूत्रं कृतिकारादक्तिनः इति अक्तिनः यदि तदेव गणसूत्रं कुर्मः सर्वतः अक्तिन्नर्थात् इति यदि न कथयामः तर्हि अक्तिनः इति उक्ते सत्येव एतावती एव उक्ते सति प्रकृते निषेधः एव न स्यात्। नाम ङीष् प्रवर्तेत तस्मात् अजननी इत्यपि अनिष्टं रूपं पक्षे स्यात् कथयति। अतः अक्तिन्नर्थादित्युक्तम् इत्युक्तिरिति भावः। अत एव अक्तिन्नर्थात् इति उच्यते इति तत्र उक्तम्। एवं खलु। प्रकृते तु अनिप्रत्ययः क्तिन्नर्थे विहितः वर्तते। प्रकृतवार्तिके च अक्तिन्नर्थात् इति निषेधः कृतः। अतः अस्मात् ङीष् न भवति। एवं खलु इति द्वितीयस्य वार्तिकस्य अर्थः। अग्रे कश्चन विचारः। ननु हन् धातोः व्याख्या द्रष्टव्या। ननु हन् धातोः स्त्रियां कर्मणि क्तिनि अनुदात्तोपदेशवनतितनोत्यादीनाम् इत्यादिना न लोपे। एवं खलु। हन् ति अनुदात्तोपदेश इत्यादि सूत्रेण न लोपः। ह ति सम्यक्। हति शब्दः सम्यक्। तस्य तिङन्तत्वात् कथं पद्धतिशब्दात् ङीष्। एवं खलु। क्तिन् प्रत्ययः वर्तते। कृतिकारादक्तिनः इत्यनेन तु निषेधः भवत्येव। सर्वतो अक्तिन्नर्थादित्येके इत्यनेन तु भवत्येव। यद्यपि क्तिन्नत्र साक्षादेव अस्ति, क्तिन्नर्थकः अन्यः प्रत्ययः नास्ति। अतः प्रथमगणसूत्रेण एव अत्र पद्धति इति शब्दात् कथं वा ङीष् स्यात् अपेक्षितः। यतोहि रूपद्वयमपि अपेक्षितं। पद्धतिः इत्यपि अपेक्षितं, पद्धति इत्यपि रूपम् अपेक्षितं। समीचीनम्। एवं तर्हि तत्र कथयति क्तिन्नन्तत्वात् इति। मूले पश्यन्तु। क्तिन्नन्तत्वात् अप्राप्ते विध्यर्थं पद्धतिशब्दः गणे पठ्यते। पद्धतिशब्दः अस्माभिः गणपाठवेलायां श्रुतः खलु। अतः क्तिन्नन्तत्वं नाम गणसूत्रेण क्तिन्नन्तत्वम् अस्ति इति कृत्वा गणसूत्रेण कृतिकारादक्तिनः इत्यनेन अप्राप्ते ङीषि विकल्पेन विध्यर्थम् अर्थात् अत्र भवतु ङीष् भवतु तदर्थं पद्धतिशब्दः गणे पठ्यते इति मूले साक्षादेव उक्तम्। बह्वादिगणः इत्यर्थः, बह्वादिगणे इत्यर्थः इति उक्तम्। कथयति। ननु पादाभ्यां हतिः इति विग्रहे कर्तृकरणे कृता बहुलमिति तृतीया समासे सुब्लुकि पाद इति पादहति इति स्थिते कथं पदादेशः। पादः पत् इत्यत्र कृतसमासान्तलोपस्य एव पादशब्दस्य ग्रहणात् इति। भत्वा भावाच्च। अस्माभिः पूर्वं पादः पत् इति सूत्रं पठितं खलु। एवं खलु। तत्र अस्मिन् प्रकरणे शब्दाधिकारप्रकरणे मूले एव पठितं वा अथवा आनुषङ्गिकतया स्मृतं वा इति नैव, मूले एव पठितम्। एवं खलु। तत्र पाच्छब्दान्तं यदङ्गं भं
तदवयवस्य पाच्छब्दस्य पदादेशः भवति। सुपदः सुपदः इत्यादीनि रूपाणि साधितानि। अत्र तानि निमित्तानि न सन्ति। पादशब्दः अत्र पदान्तः नास्ति, न च तस्य पदान्तः नास्ति। इदं तु अयं शब्दस्तु अत्र पूर्वपदत्वेन लब्धः वर्तते, एवं खलु। किञ्च भत्वमपि अस्य नास्ति। तर्हि कथं वा पादः पद इत्यनेन पदादेशः स्यात्, कथं च पद् हति इत्यवस्थायां तत्र पद्धतिः इति रूपं सिद्धं स्यात् इति चेत् तत्र कथयति पादस्य पदाज्यातिगोपहतेषु इत्यपि न सम्भवति। नाम तदपि न भवति। कुतः? आज्यादिषु एव परेषु प्रवृत्तेरित्यत आह। किम् आह? हिमकाशि हतिषु च इदं सूत्रमग्रे पठिष्यते। हिमकाशि अपि च हति, हति इति शब्दे च परतः पादशब्दस्य पद इति आदेशः भवति। तस्य अर्थम् अत्र कथयन्नस्ति व्याख्याता। कथयति हिमादिषु परेषु पादशब्दस्य पदादेशः स्यात् इति तदर्थः इति पद्भावः। तेन पद्भावः भवति। सम्यक्। अतः पद् हति तदेव तत्र पूर्ववर्णत्वेन हकारस्य धकारः भवति। पद्धति इति पक्षे पद्धति, ञीषाभावपक्षे पद्धतिः इति, अपि च ञीषि सति पद्धति इति रूपं सिद्धं भवति। झयोः न्यगरस्याम् इत्यनेन हकारस्य धकारः भवति। पद्धति इत्यपि भवितुमर्हति, पद्धति इति तु परन्तु प्रसिद्धः प्रयोगः अस्ति एव। पूर्वसवर्णः कर्तव्यः एव। समीचीनम्। इति कश्चन विशेषः अत्र उक्तः वर्तते। वस्तुतः बह्वादिगणे अन्यानि अपि गणसूत्राणि वर्तन्ते, परन्तु तेषु महान् तथा विशेषः न दृष्टः। व्याख्यातारः नैव अध्येतारः गणपाठं यदि पठिष्यन्ति तदा स्वतः एव तत्र समन्वयनं कर्तुं शक्ष्यन्ति इति कृत्वा सः नाम यत्र मुख्यः विचारः, विशिष्टः विचारः अस्ति तादृशमेव गणसूत्रमत्र गृहीतं, स्वीकृतं। गणसूत्रद्वयं तु अत्र अस्माभिः पठितमेव। कृतिकारादत्तिनः सर्वतोक्तिन्नर्थादित्येके। किञ्च पद्धतिशब्दविषये अपि कश्चन विचारः लक्षितः। ततः अग्रे सूत्रम् इदानीम् अस्माभिः पठनीयं वर्तते। सूत्रं वर्तते पुंयोगादाख्यायाम् इत्यस्ति। समीचीनं। तत्र पुंयोगात् इति सूत्रे प्रथमं पदं भवति। आख्यायाम् इति च द्वितीयं पदं भवति। एवं खलु। पुंयोगात् इति पञ्चमी भवति, आख्यायाम् इति सप्तम्यन्तं भवति। तत्र पुंसायोगः पुंयोगः एवं विगृहीतुं शक्यमिति चिन्तयामि। अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इत्यत्र अनुवर्तते। अजाद्यतष्टाप् इत्यस्मात् अतः इत्यपि अनुवर्तते। व्याख्याता किं कथयति पश्यामः। पुंयोगात् इति हेतौ पञ्चमी। अत्र दिग्योगपञ्चमी नास्ति। अर्थात् तस्मादित्युत्तरस्य इति परिभाषायाः विषयः अत्र नास्ति। येन पुंयोगात् परस्य इति अर्थः स्यात्, तादृशः अर्थः नास्ति अत्र। सम्यक्। अतः प्रकृते हेतौ पञ्चमी वर्तते। सा च पञ्चमी अस्माभिः कारकेषु इतः अग्रिमे प्रकरणे एव पठिष्यते। अस्तु।
कथयति आख्यायां हेतुः नाम तत्र कारणं सम्यक् अस्तु अग्रे गच्छति आख्यायाम् इति पञ्चम्याः सप्तम्यादेशः नाम आख्यायाम् इत्यत्र वस्तुतः पञ्चमी भवति परन्तु तस्याः सप्तम्यादेशः वर्तते प्रायः व्यत्ययेन तथा स्यात् तस्य प्रयोजनं तु अग्रे अनुपदमेव ज्ञायेत कथयति सुपां स्थाने सुपः भवन्ति इति वक्तव्यमित्युक्तेः एवं सुपां स्थाने सुपः भवन्ति इति वक्तव्यमिति क्वचित् भाष्ये उक्तं स्यात् इति उक्तं वर्तते वेदे प्रायः इति चिन्तयामः अग्रे कथयति आख्या इत्यनेन वाचकः शब्दः विवक्षितः आख्यादिशब्दः प्रयुक्तः खलु तस्य सप्तमी दृश्यते तस्य आख्या इत्यस्य वाचकः इति शब्दः उच्यते वाचकः इति अर्थः विवक्षितः वर्तते वाचकः नैव वाचकः शब्दः विवक्षितः वर्तते शब्दः वाचकः भवति खलु मानव वाच्यः तु भिन्नः भवति वाच्या आकृतिविशेषः भवति अथवा पदार्थविशेषः भवति कथयति कस्य वाचकः इति अपेक्षायां पुंयोगात् उपस्थितत्वात् पुंसः इति लभ्यते पुंसः वाचकः कथयति तथा च आख्यायाम् इत्यनेन पुंसि प्रसिद्धात् शब्दात् इति लभ्यते आख्यायाम् इति पदेन पुंसि प्रसिद्धः यः कश्चन शब्दः पुल्लिङ्गे प्रसिद्धः यः शब्दः तस्मात् इति अर्थः प्राप्तो भवति अग्रे कथयति पुंयोगात् इति स्त्रियाम् इत्यत्र अन्वेति तस्य सम्बन्धः स्त्रियाम् इत्यत्र वर्तते तथा च पुंयोगमाश्रित्य लक्षणया स्त्रियां वर्तमानादिति लभ्यते तदाह या पुमाख्या इत्यादिना इत्युच्यते सूत्रार्थः द्रष्टव्यः या पुमाख्या पुंयोगात् स्त्रियां वर्तते ततः ङीष् स्यात् नाम पुरुषेण सह सम्बन्धकारणात् यदा पुंवाचकात् शब्दात् पुंवाचकः शब्दः यः भवति सः यदा स्त्रीलिङ्गे अस्माभिः प्रयोक्तुम् इष्यते तदा पुंवाचकात् शब्दात् यदि सः शब्दः अदन्तः भवति तर्हि तादृशात् अदन्तात् शब्दात् ङीष् इति प्रत्ययः भवति इति अर्थः सरलतया अवगन्तुं शक्यः पुरुषेण सह सम्बन्धकारणात् पुंलिङ्गे विद्यमानः यः शब्दः ततः स्त्रियां ङीष् इति प्रत्ययः भवति उदाहरणेषु इतोपि स्पष्टी भविष्यति यानि उदाहरणानि अग्रे अत्र पठ्यमानानि वर्तन्ते अथवा पठ्यमानं यद् उदाहरणं वर्तते तत्र पुनः भवन्तः सूत्रार्थस्य एकवारम् उपस्थितिं कारयित्वा स्पष्टीकरणं कर्तुं शक्नुवन्ति ङीष् इति मूले उक्तं खलु ङीष् स्यात् कथयति अन्यतो ङीष् इत्यतस्तदनुवृत्तेरिति भावः वोतो गुणवचनात् इति पूर्वसूत्रे तु गुणवचनात् ङीवाद्युदात्तार्थः इति वार्तिकात् ङीप् लब्ध इति न तत्र अस्य अनुवृत्तिः वोतो गुणवचनात् इति पूर्वसूत्रे गुणवचनात् ङीप् आद्युदात्तार्थः इति वार्तिकात् ङीप् लब्धः तत्र ङीप् भवति इति न तत्र अस्य अनुवृत्तिः नाम तस्मिन् सूत्रे अस्य अनुवृत्तिः नास्ति पश्यन्तु पुनः विशेषेण बोधयन् अस्ति अथवा तत्र प्रकाशं कुर्वन् अस्ति यः विषयः पूर्वमुक्तः तं विषयं विशेषेण अत्र कथयन् अस्ति एवं खलु नाम वोतो गुणवचनात् इति बालमनोरमाकारमते तत्र ङीबेव ङीष् इति न परन्तु अत्र द्रष्टव्यमस्ति अन्यैः विद्वद्भिः कुतः ङीष् स्वीकृतः एषः यद् वार्तिकम् आदाय उपस्थापयति तत्र ङीपम् उपस्थापयति गुणवचनात् ङीबाद्युदात्तार्थः
इदं वार्तिकं भाष्ये सिद्धान्तत्वेन उक्तं वा अथवा क्वचित् पूर्वपक्षत्वेन उक्तं वा इति एकवारम् उद्ग्रन्थः एव अत्र द्रष्टव्यः स्यात्। तत्र नाम एषः अस्माकं वोतो गुणवचनात् इत्यत्र तत्त्वबोधिनिकारेण किमपि उक्तं वा? ङीष् भवति वा ङीप् भवति वा इति तु सः चर्चामेव न कृतवान्। एवं खलु? भवतु, प्रकृतमनुसरामः। उदाह्रियते गोपस्य स्त्री इति। एवं खलु? कथयति गाः पाति इति गोपः, आतोऽनुपसर्गे कः, तत्र गो उपपदे सति, गो इति उपपदे सति आतोऽनुपसर्गे कः इत्यनेन पाति, पा इति पाधातुः भवति खलु, तस्मात् क प्रत्ययः भवति। पा इत्यत्र आ इत्यस्य लोपः भवति, आतोलोपीति च गोप इति शब्दः सिद्धः भवति। अस्य क इति प्रत्ययस्य तु अ इति अवशिष्यते। ततः तज्जायायां तु गोरक्षणाभावे अपि तद्भार्यात्वात् तद्व्यपदेशः इति। नाम तज्जायायां, जाया अर्थात् पत्नी, नाम गोपस्य पत्नी वर्तते, गोरक्षणाभावे अपि सा गाः न रक्षन्ती वर्तते, अथवा सा गाः न पान्ती वर्तते, रक्षन्ती वर्तते इत्यर्थः, न रक्षन्ती वर्तते। तद्भार्यात्वात् तद्व्यपदेशः, परन्तु तस्य भार्या अस्ति सा, अतः गोपत्वव्यपदेशः अस्यामपि भवति, अर्थात् पुंयोगः अस्ति अत्र। नाम अनेन कारणेन पुंयोगः अत्र कल्प्यते इति भावः। तथेति ततश्च पुंयोगमाश्रित्य लक्षणया स्त्रियां वर्तमानत्वात् ङीषि यस्येति च इत्यकारलोपिति भावः। गोप ई, यस्येति च इत्यनेन अकारलोपः, गोपु ई, गोपी इति रूपं सिद्धं भवति। समीचीनम्। अधुना भवन्तः पुनः सूत्रार्थविचारम् अस्मिन् उदाहरणे कर्तुं शक्नुवन्ति। अस्तु, अग्रे कथयति हरेः स्त्री, शम्भोः स्त्री इत्यादौ न ङीष्। अत्र ङीष् न भवति, कुतः? स्त्रीप्रत्ययविधिप्रकरणे अत इत्यनुवृत्तेः। स्त्रीप्रत्ययविधिप्रकरणे सर्वत्र अतः इति अनुवर्तते, नाम अकारान्तात् भवति। क्वचित् विशिष्टाः अपवादाः भवन्ति, परन्तु प्रायशः सर्वत्र अकारान्तात् प्रत्ययः भवति। कथयति या तु स्वयमेव गाः पाति न तु गोपस्य स्त्री। एवं खलु? सा तु गोपा, वा न वा? तत्र गोपशब्दस्य स्वतैव स्त्रियां वृत्त्या पुंयोगादवृत्तेः, तत्र पुंयोगः नास्ति, अतः सा तु गोपा इत्येव भवति। अत्र सैद्धान्तिकाः विचाराः वर्तन्ते, पठनीयाः, अवधानेन श्रोतव्याः। यद्यपि सद्यः मूलेनोक्ताः, परन्तु उत्तरोत्तरमग्रे प्रकरणानि आगमिष्यन्ति यानि, तत्र एते विचाराः श्रोतुं कदाचित् लभ्येरन्। तदा पौर्वपर्यपरिचयपूर्वकं वयं तत्र तान् विषयान् स्पष्टीकर्तुं किञ्चित् सामर्थ्यं लभामः। अतः एते विषयाः ये सद्यः अस्माकं बुद्धेः ऊर्ध्वं भवन्ति, अतिरिक्तविषयाः ये व्याख्यायां पठिताः भवन्ति, ते अवश्यं पठनीयाः, श्रोतव्याः। श्रोतुम् अवगन्तुं यत्नः कर्तव्यः, न अवगम्यते चेत् चिन्ता नास्ति। अन्यथा यदा तस्य समुचितः पौर्वापर्यसम्बन्धकालः उपस्थितः भवति, तदा वयं तान् विषयान् अवगन्तुं शक्नुमः एव। अग्रे उच्यते न च, अस्तु, इतः अग्रे पठिष्यामः तर्हि। अद्यतनपाठः अत्रैव उपसंह्रियते।
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे 28तमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।